ले लो, ओम ले लो औटी फिर से। ओम कुलानाम शुभदा शांता सर्वदा कुलवर्धनम। भरो अच्छे से भरो। पहले ओम श्री कुल देवताय स्वाहा। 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 श्री कुल देवताय स्वाहा। ओम श्री कुल दिव्ये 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 स्वाहा। श्री सद्गुरुदेवाय स्वाहा। श्री सद्गुरुदेवाय स्वाहा। ओम श्री सद्गुरुदेवाय स्वाहा। जय छिड़को। अनेना कृतेन होमेन कुल देवता कुल देवी गुरु महाराज होमम प्रियताम नमः। फिर से औरती ले लो। ओम श्रीमन् महागणाधिपताय स्वाहा। उमा महेश्वराभ्यां स्वाहा। सच्चिप्रन्द्राभ्यां स्वाहा। वाणीहिरण्यगर्भाभ्यां स्वाहा। इष्टदेवताभ्यो स्वाहा। कुलदेवताभ्यो स्वाहा। ग्राम देवताभ्यो स्वाहा। स्थान देवताभ्यो स्वाहा। वासुदेवताभ्यो स्वाहा। सर्वेभ्यो देवेभ्यो स्वाहा। सर्वेभ्यो ब्रह्मणेभ्यो स्वाहा। सर्वेभ्यो तीर्थ।